लयाति त्यजन्देहं सयति परमां गतिम् अनन्या चेता सततं यो मां स्मरति नित्यश तस्याहं सुलभ पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता आब्रह्म भुवनालोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्त महर्य ब्रह्मणो विदु रात्रिं युगसहस्रान्ता तेहो रात्रिविदो जना अव्यक्ता व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयन्ते रात्र्यागमे वस पार्थ प्रभवन्त्यहरागमे परस्तस्मास्तु भावोऽन्य अव्यक्तो व्यक्तात् सनातन यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति। अस्तु। सरस। वनकण हेमांगी ओमित्येकाक्षरं ब्रह्म व्यवहारमामनुस्मरन् य प्रयान्ति त्यजन्देहं स यातिं परिमागतिम् अनन्यचेता सततं यो मां स्मरन्ति नित्यश तस्याहं सुलभ पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानं संसिद्धिं परिमागता आब्रह्मभुवनालोका पूर्णावतिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं महर्यो ब्रह्मणो विदु रात्रियुगसहस्रान्ता त्रयो रात्रविदो जना मां भूतग्रामं स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमेशः पार्थ प्रभवन्तः रागमे परसस्मातु भावोऽन्य अव्यक्तो व्यक्ता सनातन स यस सर्वेषु भूतेषु नश्यन्ति न विनाशति। थैंक यू। वणकट साहिल ओमित्येकाक्षरं ब्रह्म व्यवहारमामनुस्मरन् यः प्रयाति त्यजन्देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता आब्रह्मा भुवनालोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं हर्यद् ब्रह्मणो विदु रात्रिं युगसहस्रान्तां तेहो रात्रविदो जना अव्यक्ताद्व्यक्तः सर्वा प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतिग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वसः पार्थ प्रभवत्यः रागमे परस्तस्मातु भावोऽन्यो अव्यक्तो व्यक्ता सनातन यः स सर्वेषु भूतेषु
નશ્યત્સુ ન વિનશ્યતિ. આભાર. ખૂબ સરસ. ફાઇન. પાટણવાડિયા રોહિત મોહિત સોરી. ઓમિત્યેકાક્ષરમ બ્રહ્મ વ્યવહારમાં મનુસ્મરમ યહ પ્રયાતિ ત્યજન દેહમ સહયાતિ પરમામ ગતમ અનન્ય ચેતા સતતમ યોમા સ્મરતિ નિત્યસમ તસ્યહમ સુલભ પાર્થ નિત્યયુક્તસ્ય યોગિનઃ મામુપેત્તે પુનર્જન્મ દુઃખાલયમસ્વાસ્વતમ નાપ્નુવન્તિ મહાત્માનમ સંસિદ્ધિમ પરમામ ગતમ. આ બ્રહ્મ ભુવનલોક પુનરાવર્તિનોર્જન મામુપેત્ય તુ કૌન્તેય પુનર્જન્મ ન વિદ્યતે. સહસ્રયુગ પર્યંતમ હયર્ધ બ્રહ્મણો વિદુ રાત્રિમ યુગ સહસ્રાંતમ તેહોરાત્રવિદો જના અવ્યક્તાદ્વ્યક્ત સર્વા પ્રભવ્યંત હરાગમે રાત્ર્યાગમે પ્રલીયન્તે તત્રેવાવ્યક્ત સંજકે ભૂતગ્રામ સૈવાયમ ભૂત્વા ભૂત્વા પ્રલીયતે રાત્ર્યાગમે વસ પાર્થ પ્રભવ્યંત હરાગમે પરસ્તસ્માતુ ભાવોન્યો અવ્યક્તો વ્યક્તા સનાતન સનાતન યસ સર્વેષુ ભૂતેષુ પરસ્સુનમાસનમ અસ્તુ. સરસ. આગળના સ્પર્ધક છે પટેલ જયેશભાઈ. ઓમિત્યકાક્ષરમ બ્રહ્મ યોમા સ્મરતિ નિત્યશ વ્યવહારમાનુસ્મરણમ યહ પ્રયાતિ તજ્યદેહ સ યાતિ પરમામ ગતમ અનન્યચેતાઃ સતતમ યોમા સ્મરતિ નિત્યશ તસ્ય સુલભઃ પાર્થ નિત્યયુક્તસ્ય યોગિનઃ મામુપેત્ય પુનર્જન્મ દુઃખાલયમ શાશ્વતમ નાપુનાવન્તિ મહાત્માહમ સંસિદ્ધમ પરમામ ગતમ. આ બ્રહ્મ ભુવનાલૌકા પુનરાવર્તિનો અર્જુના મામુપેત્ય તુ કૌન્તેય પુનર્જન્મ ના વિદ્યતે. સહસ્રયુગઃ પર્યાપ્તમ હર્યદ બ્રહ્મણો વિદુ રાત્રગામયો સહસ્રાણામ તહો રાત્રવિદો જના અનન્યચેતા અવ્યક્તાવ્યક્ત સર્વા પ્રભવંત રાગમે. સરસ. પ્રજાપતિ સિદ્ધ ગોવિંદ. प्रत्येकाक्षरं ब्रह्म व्यवहारन्मामनुस्मरणः यः प्रयाति त्यजन् देह स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यश तस्य सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्माहं संसिद्धिं परमां गता. आ ब्रह्मा पुनालौका पुनरावर्तिनो जना मामुपेत्य तु कौन्तेय पुनर्जन्म न विगते. सहस्रयुगपर्यन्तम् अहर्यद्धं ब्रह्मणो विदु रात्रिं युगसहस्रान्ता
तेहोरात्रविदो जना अव्यक्तादव्यक्तः सर्वा प्रभवन्त्यहरागमे रात्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतगामसेवायं भूत्वा भूत्वा प्रलीयते रात्यागमे वसः पार्थ प्रभवन्त्यहरागमे परस्तस्मास्तु भावोऽड्यो अव्यक्तो व्यक्तसनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति. સરસ. આગળના સ્પર્ધક છે લૌહાર કંચન સુનિલલાલ. નથી. મિસ્ત્રી નચિકેત. ओमितेकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रायति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यस तस्माहं सुलभः पार्थ नित्ययुक्तस्य योगिन मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं प्राप्नुवन्ति महात्मानः संसिद्धिं परमां गता आब्रह्मभुवनालोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यत् ब्राह्मणो विदु रात्रियुगसहस्राणां ते होरात्रिविदो जना अव्यक्तादव्यक्तव्य सर्वप्रबन्धरागमे रात्यागमे प्रलीयन्ते तत्रैवाबद्धसाङ्ख्यके भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मास्तु भावोऽन्यो व्यक्तो व्यक्ता सनातन यस सर्वेषु भूतेषु नश्यस्तु न विनश्यति. अस्तु. સરસ. જાદવ ધ્રુવ કલ્પેશસિંહ. પવાર પ્રાચી. ओमित्येकाक्षरं ब्रह्म व्यवहारमामनुस्मरणं यः प्रयाति तच्च देहं सः याति परमाग्रनम् अनन्यचेताः सततं यो मा स्मरति नित्यशः तस्य सुलभः पार्थ नित्ययुक्तस्य योगिनं मामुपेत्ये पुनर्जन्म दुःखालये शाश्वतं नाप्नुवन्ति महात्मा संसिद्धिं परमाग्रतम् आब्रह्मदवनालोका पूर्णावर्तिनो जना मामुपेत्ये तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहल्यब्रह्मणो विदु रात्रिं युगसहस्रान्त तेहो रात्रिविदो जना अव्यक्तो व्यक्तः सर्वाय प्रभव्यक्तः राग्रमे रात्याङ्गमेव प्रलीयन्ते तत्रे व्यावकसंज्ञके भूतग्रामसः एवाय भूत्वा भूत्वा प्रलीयते रात्याङ्गमेव सह पार्थ प्रभाव्यक्तः राग्रमे. थैंक यू. શ્લોક બાકી. ઠાકોર રોશની. ओमित्येकाक्षरं ब्रह्म व्याहर मामनुस्मरन् यः प्रयाति तजं देहां स याति परमां गतिम् अनन्यचेतः सततं यो मा स्मृति नित्यशः तस्य
ખૂબ સરસ રજૂઆત. અને આજના હરીફાઈના છેલ્લા સ્પર્ધક છે એજાન કોમલ. કોમલ ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति तयं देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यसः तस्याहं सुलभपार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमा शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धि परमां गतः अब्रह्मा भुवनालोकः पुनर्वर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहयद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं तेहो रात्रिविदो जनः अव्यक्ताद्व्यक्ताः सर्वाः प्रभवन्ते हराङ्गमे रात्रिगमे पलीयन्ते तत्रैव भक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा पलीयते रात्रिगमे वस पार्थ प्रभवन्ते हराङ्गमे परदिस्मातु भाव्यन्यो अव्यक्तो व्यक्त सनातनः यः स सर्वेषु भूतेषु नश्येषु न विनश्यति. धन्यवाद. ખૂબ સરસ.